अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सर्वेभ्यो नमांसि। महाकाव्यव्याख्यानमालायाः अद्य दिवसीयोपाख्याने महाकविकालिदासविरचिते कुमारसम्भवाख्ये महाकाव्ये प्रथमसर्गस्य 3 श्लोकाः सम्प्रति व्याख्यायन्ते। तत्र पुष्पं प्रवालोपहितं यदि स्यात् मुक्ताफलं वा स्फुटविद्रुमस्थं ततोऽनुकुर्याद्विशदस्य तस्याः ताम्रोष्ठपर्यस्तरुचस्मितस्य। सम्प्रति एतावत्पर्यन्तं भगवत्याः पार्वत्याः चरणाङ्गुष्ठादारभ्य मुखपर्यन्तं कालिदासेन वर्णनं विहितं। सम्प्रति मुखगतान् अवयवान् वर्णयितुम् आदौ भगवत्याः मन्दस्मितं तावद्वर्णयति। तेन कथितं पुष्पम् अर्थात् धवलपुष्पम् इत्यर्थः। पुष्पं प्रवालोपहितं यदि स्यात् मुक्ताफलं वा यदि स्फुटविद्रुमस्थं स्यात् ततः तस्याः ताम्रोष्ठपर्यस्तरुचः स्मितस्य अनुकुर्यात् इति अन्वयः। यदि भगवत्याः स्मितस्य वर्णनं कार्यं चेत् एतादृशम् उपमानं तावल्लोके भवेत् इति कवेः अभिप्रायः। यस्माद्धेतोः एतादृशम् उपमानं नास्ति लोके, तस्मादेव भगवत्याः स्मितस्य उपमानं दातुं न शक्नुमः, अथवा भगवत्याः स्मितम् अनुपमं विद्यते इति अभिप्रायः। प्रायेण भगवत्याः वर्णनसमये सर्वमपि साक्षात् प्रकृतिः सा, तस्मात् यानि यानि अवयवानि सन्ति पार्वत्याः तानि सर्वाण्यपि निरुपमानि एव, उपमारहितानि एव भवन्ति। तथापि कवेः तावद् अत्रैव कौशलं यत् उपमाराहित्यमपि कीदृशैः प्रकारैः कविः वर्णयति इत्यत्रैव महाकवित्वं तावत् सिद्ध्यति इति मन्यामहे। तत्र तु कालिदासः देवायते, देववदाचरति। नान्योऽस्ति कश्चन कविः यः निरुपमत्वम् एवं वर्णयेत। अस्तु तावत्। यदि पुष्पम् अर्थात् धवलपुष्पं श्वेतपुष्पं प्रवालोपहितं स्यात्, प्रवालः अर्थात् रक्तपल्लवः, रक्तकुसुमः। यदि धवलपुष्पं शुभ्रवर्णे विद्यमानं धवलपुष्पं यदि रक्तपल्लवे उपहितं न्यस्तं यदि भवति चेत् लोके, अथवा मुक्ताफलं मौक्तिकं स्फुटविद्रुमस्थं, स्फुटं स्पष्टं प्रकाशमानं विद्रुमाख्यं यद्रत्नं विद्यते तत्तु रक्तवर्णं वर्णात्मकं भवति विद्रुमः। तादृशे विद्रुमे रत्ने यदि मुक्ताफलं भवति चेत्, यदि रक्तपल्लवे धवलपुष्पं भवति चेत् तर्हि तस्याः पार्वत्याः स्मितस्य मन्दहासस्य, विशदस्य स्पष्टतया विद्यमानस्य मन्दहासस्य अनुकरणं कुर्यात् इत्यर्थः। किम् अनुकरणं कुर्यादिति चेत् यद् उपमानं भवति तदेव पार्वत्याः मन्दहासस्य अनुकरणं कुर्यात्। किन्तु पार्वत्याः मन्दहासस्य अनुकरणं न कोऽपि लोके करोति। किमर्थमिति चेत् तादृशस्य कस्यचित् अनुकरणकरणयोग्यस्य पदार्थस्य अभावादेव न कोऽपि पदार्थस्तावत् पार्वत्याः मन्दस्मितस्य मन्दहासस्य अनुकरणं कर्तुं शक्नोति इति अभिप्रायः। विशदस्य अर्थात् अत्यन्तधवलस्य इत्यर्थः। अपि च अन्यदपि विशेषणान्तरं तत्र प्रयुक्तं
ताम्रोष्ठपर्यस्तरुचः ताम्रे रक्ततरे ताम्रम् अर्थात् रक्ततरम् अत्यन्तरक्तम् इत्यर्थः ताम्रे रक्ततरे ओष्ठे ओष्ठद्वयं ताभ्याम् ओष्ठाभ्यां पर्यस्ता परितः क्षिप्ता या कान्तिः या शोभा विद्यते तादृशशोभावतः स्मितस्य मन्दहासस्य इत्यर्थः। मन्दहासोऽपि पार्वत्याः कथमस्ति इति चेत् अत्यन्तरक्तवर्णात्मकाभ्याम् ओष्ठाभ्यां तत् तावत् पर्यस्तं विद्यते, परितः आक्षिप्तं विद्यते। द्वयोः रक्तवर्णयोः ओष्ठयोः मध्ये तस्याः मन्दहासो विद्यते इति तु तात्पर्यार्थः। अस्तु, एवम् अत्र अस्मिन् श्लोके कालिदासेन तावत् न केवलं पार्वत्याः मन्दहासस्य वर्णनं कृतम्, अपि तु तस्याः ओष्ठद्वयस्यापि वर्णनं विहितम् इति भाति। अत्र यद्यर्थोक्तौ च कल्पनम् इति काव्यप्रकाशकारोक्तलक्षणानुसारेण अतिशयोक्तिः अलङ्कारः भवति इति विवरणकाराः आहुः। तत्तु तथैव विद्यते इति भाति। अपि च अन्येपि बहवो अलङ्काराः अत्र सम्भावयितुं शक्यन्ते। तत्तु सर्वेषां प्रायशः श्लोकानां सत्यमेव प्रतिभाति। अस्तु तावत् एवं पार्वत्याः मन्दस्मितस्य तथा च तस्याः ओष्ठद्वयस्य च वर्णनं विधाय अग्रे तस्याः स्वरमाधुर्यं सम्प्रति वर्णयति कालिदासः। स्वरेण तस्याम् अमृतश्रुतेव सञ्जल्पितायामभिजातवाचि अप्यन्यपुष्टा प्रतिकूलशब्दा श्रोतुर्वितन्त्रीरिव ताड्यमाना। अभिजातवाचि तस्याम् अमृतश्रुता इव स्वरेण सञ्जल्पितायां सत्याम् अन्यपुष्टापि श्रोतुः प्रतिकूलशब्दा सञ्जायते इति अर्थः। स्थूलतः तात्पर्यं यदि पश्यामश्चेत् तदा भगवत्याः पार्वत्याः वाक्सौन्दर्यं वचनसौन्दर्यं कीदृशं विद्यते, स्वरमाधुर्यं कीदृशं विद्यते इति चेत् यदा सा भगवती वक्ति वदति भाषते तदा अत्यन्तमधुरवाक् कोकिलोऽपि श्रोतुः प्रतिकूलत्वं जनयति इत्यर्थः। अर्थात् पार्वत्याः स्वरेण सह यदि वयं तुलनां कुर्मः कोकिलस्य ध्वनेः, तर्हि कोकिलस्य ध्वनिरेव तावत् कटुवद् आचरति, तदेव प्रतिकूलतया आचरति इति अभिप्रायः। अनेन लोके सहजतया सृष्टौ प्रकृतौ वा विद्यमानः मधुरवाग् यः अस्ति कोकिलः, कोकिलाख्यः पक्षी यो अस्ति, तस्मादपि अधिकतरं सौन्दर्यं माधुर्यं च पार्वत्याः वचसि विद्यते इति तात्पर्यार्थः। अभिजातवाची इति अभिजातशब्दोऽयं लक्षणया सुकुमारार्थपर्यवसायी इति विवरणकाराः आहुः। तेन सुकुमारवाग् यस्याः सा अभिजाता वाक् यस्याः सा अभिजातवाक् तस्याम् अभिजातवाची इति भवति। वाक्शब्दस्त्रीलिङ्गः। अभिजातशब्दस्य सुकुमारत्वम् अर्थः, तस्मात् सुकुमारवाणी इत्यर्थः। सुकुमारवाण्यां तस्याः स्वाभाविकं तावत् सुकुमारवाणी इति अभिप्रायः। यदा सा अमृतश्रुतेव स्वरेण अमृतं स्यन्दति पीयूषं स्रावयति इति अमृतश्रुत्। अमृतश्रुतेन स्वरेण सञ्जल्पितायां यदा सा जल्पते, यदा सा भाषते, यदा सा कथयति वदति, तदा अन्यपुष्टा अपि, अन्यपुष्टा अर्थात् कोकिला इत्यर्थः। अन्यपुष्टा अपि श्रोतुः, यः श्रोता विद्यते तस्य श्रोतुः प्रतिकूलशब्दा सञ्जायते। प्रतिकूलशब्दः, प्रतिकूलः विरुद्धो शब्दः।
एकवारं यदि कश्चन पार्वत्याः स्वरं शृणोति चेत् तर्हि तदनन्तरं पश्चात् कदापि कोकिलस्वरमपि श्रोतुं सः न प्रवर्तते इति अभिप्रायः। तस्य तावत् उपमां सम्प्रति प्रस्तौति कालिदासः। किं तदुपमा, का सा उपमा इति चेत् ताड्यमाना वितन्त्रीः इव। ताड्यमाना अर्थात् ये वाद्यं गान्धर्वविद्यां सङ्गीतशास्त्रं वा न जानन्ति तैः अज्ञैः मूढैः शास्त्र अनभिज्ञैः ताड्यमाना आहन्यमाना तन्त्रीः इव। सापि वितन्त्रीः इव, विरुद्धाः तन्त्रीः इव। वीणावादकानां समूहे यदि कश्चन अज्ञो वर्तते, सोऽपि यदि वीणावादनकर्मणि प्रवृत्तो भविष्यति, तदा वीणावादननिपुणेषु वीणानादं कुर्वत्सु सत्सु तेषु मध्ये वीणा अनभिज्ञः यदा स तु वीणां वादयितुं न शक्नोति, तस्मादेव कालिदासेन अत्र पदं प्रयुक्तं वीणां स ताडयति। यदा सः वीणां ताडयति तदा यादृशी प्रतिकूलता श्रोतॄणां हृदये जायते, तादृशी एव प्रतिकूलता भगवत्यां पार्वत्यां भाषमाणायां सत्यां कोकिलस्य स्वरस्य श्रवणे संजायते इति अर्थः। यदा खलु कश्चन सुकृती चेतनः यदि पार्वत्याः स्वरं शृणोति, भगवत्याः स्वरं शृणोति चेत् तदनन्तरं लोके यावन्तमपि सुन्दरं स्यात्, सौन्दर्ययुक्तं स्यात् सङ्गीतं स्वरं वा, तथापि तत्स्वरः तत्सङ्गीतं तस्मै न रोचते। एतत्तु प्रायेण अनुभवसिद्धम्। यदि नाम कश्चन श्रीकृष्णस्य वाणीम् एकवारमपि श्रुतश्चेत् स किम् अस्माकं वाणीं शृणोति वा, अथवा शृणुयात्, अस्माकमपि वाणीं शृणुयात् सः, किन्तु तादृशी अभिरुचिः अस्मदीया या वाणी विद्यते तस्यां न भवेत् तस्य कृते। एवमेव पार्वत्याः स्वरं सोऽपि स्वरः कीदृशो विद्यते इति चेत् अमृतस्रुतेव स्वरेण इति कथितम्। अमृतं श्रावयति, प्रतिपदम् अमृतं श्रावयति, पीयूषं श्रावयति। अमृतनिष्यन्दिनी वाणी पार्वत्याः, तादृशीम् अमृतनिष्यन्दिनीं वाणीं सकृदपि यदि नाम कश्चन शृणोति तर्हि कोकिलस्तु कुत्रत्यः। तस्मादेव कालिदासेन कथितं यत् अन्यपुष्टा अपि कोकिला अपि प्रतिकूलशब्दा, प्रतिकूलकरी शब्दवती सम्भवति इति अभिप्रायः। एवं पार्वत्याः स्वरमाधुर्यम् अत्र कालिदासेन कथितं। यतो हि अत्र उपमानाद् उपमेयस्यैव वैशिष्ट्यं प्रतिपादितं, तस्मात् व्यतिरेकः इत्याख्यः अलङ्कारः भवति। तदपि सुन्दरतरं कालिदासेन प्रतिपादितम् इति उक्त्वा अन्तिमः श्लोकः अद्य दिवसीय उपाख्यानस्य। प्रवातनीलोत्पलनिर्विशेषम् अधीरविप्रेक्षितमायताक्ष्या तया गृहीतन्नु मृगाङ्गनाभ्यः ततो गृहीतन्नु मृगाङ्गनाभिः। सम्प्रति तस्याः कटाक्षं वर्णयति कालिदासः। आदिशङ्कराचार्याः कनकधारास्तोत्रायाम् आहुः यत् भगवत्याः कटाक्षदृष्टिरपि तावत् अस्माकं कृते यदि प्राप्यते चेत् तर्हि सोऽपि पण्डितः सञ्जायते, कविर्भवति, आढ्यो भवति, सर्वं प्राप्नोति सः लोके यदि भगवत्याः कटाक्षमात्रमपि चेत् लभ्यते।
तादृशं तस्याः पार्वत्याः कटाक्षमस्ति इति तु तत्त्वार्थः, योगार्थः। तादृशस्य कटाक्षस्य वर्णनं कालिदासः सम्प्रति करोति। सन्ति बहुविधाः दृष्टयः, ऊर्ध्वदृष्टिः, तिर्यग्दृष्टिः, अधोदृष्टिः, प्रसन्नदृष्टिः, अर्वाग्दृष्टिः इत्यादयः बहुविधाः दृष्टयः सन्ति। तत्र कटाक्षमपि विद्यते। कीदृशं कटाक्षं पार्वत्याः अस्ति इति चेत् प्रवातनीलोत्पलनिर्विशेषम् अधीरविप्रेक्षितम्। आयताक्ष्या तया मृगाङ्गनाभ्यो गृहीतं नो उत मृगाङ्गनाभिः ततो गृहीतं नो। अत्र कविः सन्दिह्यमानो विद्यते, स्वयम् अनध्यवसितः कविः। एतादृशं कटाक्षं किं पार्वत्या मृगाङ्गनाभिः हरिणीभिः स्वीकृतं वा उत याः खलु मृगाङ्गनाः सन्ति ताः पार्वत्याः सकाशात् ईदृशं कटाक्षं प्राप्तवत्यो वा प्राप्तवन्त्यः वा इति। अत्र सन्देहो विद्यते कवेः। मृगाङ्गनाभिः पार्वत्याः सकाशात् कटाक्षं प्राप्तं वा उत पार्वती स्वयमेव मृगाङ्गनाभ्यः कटाक्षं गृहीतवती वा इति संशयः विद्यते। किमर्थम् इति चेत् प्रपातनीलोत्पलनिर्विशेषं तावत् तस्याः अधीरविप्रेक्षितं विद्यते। आयताक्ष्या विशालनेत्रायाः इत्यर्थः। दीर्घनयना इति पार्वती भगवती प्रसिद्धा विद्यते। पुनः तावत् आदिशङ्कराचार्याः स्वकीये भगवती स्तोत्रे आहुः दीर्घनयनाम् इति ते ऊचुः। किमर्थं सर्वत्र आदिशङ्कराचार्याणां स्तोत्रादेव संवादः दीयते इति चेत् सर्वमिदं योगभूमौ योगमार्गे दृश्यमानाः सत्यविषयाः सन्ति। तस्मादेव तस्य प्रमाणं तस्य संवादस्तु कश्चन योगी एव दद्यात्, नास्मादृशाः दातुं शक्नुमः। अत एव आदिशङ्कराचार्यस्य स्तोत्राणां संवादः अत्र पदे पदे दीयते। वस्तुतः यत् किञ्चिदपि वर्णनं कालिदासेन पार्वत्याः कुमारसम्भवमहाकाव्ये विहितं तत्सर्वमपि अथवा तस्य सर्वस्यापि वर्णनस्य संवादः सादृश्यं वा आदिशङ्कराचार्याणां स्तोत्रसाहित्ये, तत्रापि विशिष्य भगवतीस्तोत्रसाहित्ये द्रष्टुं शक्नुमः इति दृढा मे मतिः। अस्तु तावत् प्रवातनीलोत्पलनिर्विशेषं, निर्विशेषं सदृशम् इत्यर्थः, अभिन्नम् इत्यर्थः। विशेषं नास्ति इति निर्विशेषं, विशेषं नास्ति इति चेत् सामान्यं, सामान्यम् अर्थात् सदृशम्। अभिन्नं केन सह भिन्नं? प्रवातनीलोत्पलेन निर्विशेषं। प्रवातः यस्मिन् देशे प्रकृष्टो वातः विद्यते सः प्रदेशः प्रवातदेशः इति कथ्यते। प्रकृष्टः अर्थात् अधिकः, अधिकं यत्र वायुर्वाति सः प्रदेशः प्रवातप्रदेशः इति कथ्यते। तत्रत्यं प्रवातदेशे उत्पद्यमानं यत् नीलोत्पलं विद्यते तेन सदृशं तस्याः कटाक्षम् इत्यर्थः। प्रवातनीलोत्पलेन सदृशं निर्विशेषं सदृशं तस्याः अधीरविप्रेक्षितम्। अधीरम् अर्थात् चपलं चञ्चलम् इत्यर्थः। धीरं स्थिरम् इति अभिप्रायः। अधीरविप्रेक्षितं, विप्रेक्षितं दृष्टिः, कटाक्षम् इत्यर्थः। अधीरं विलोकनं, चपलं चञ्चलं तत्कटाक्षम् आयताक्ष्याः विस्तृतनेत्रया तया तादृश्या पार्वत्या विशालनेत्रया दीर्घनेत्रया तया पार्वत्या तादृशम् अधीरविप्रेक्षितं चञ्चलवत् कटाक्षं प्रवातनीलोत्पलनिर्विशेषं प्रवातदेशोद्भवनीलोत्पलवत् अधीरविप्रेक्षितं चञ्चलं यत् कटाक्षं तत् दीर्घनयनया पार्वत्या किं
मृगाङ्गनाभ्यः गृहीतम् अथवा ततः पार्वत्याः सकाशात् ताभिः मृगाङ्गनाभिः गृहीतं वा इति कविः अत्र सन्दिह्यते इति हेतोः अत्र सन्देहालङ्कारः अपि विद्यते इति वक्तुं शक्नुमः। अस्तु, एवं पार्वत्याः स्मितस्य, मन्दहासस्य, स्वरमाधुर्यस्य तथा च तस्याः कटाक्षस्य च वर्णनं त्रिषु श्लोकेषु कालिदासेन प्रतिपादितम् इति एतावदेव उक्त्वा विरमामि। धन्यवादाः।